तवेदसे सुनवाम सोममरादीयतो निदहादिवेदः सनः पथदुर्गान् विश्वानावेव सिन्धुम् दुरितात्यग्निः तामग्निवर्णाम् तपसा ज्वलन्तीम् वैरोचनीम् कर्मफलिजुष्टाम् दुर्गाम् देवीगुम् शरणमहम् प्रपद्ये सुतरसितरसे नमः। अग्ने त्वम् पारयानव्योऽस्मान् स्वस्तिभिर्दुर्गान् विश्वाम् पूष्टपृथ्वी बहुलान् उर्वी भवातोकायतनयाय शय्योः विश्वानिनो दुर्गः जातवेद सिन्धुम् ननावा दुरितादिवर्षे अग्ने अत्रिवन्मनसा गृणानो अस्माकम् भोज्यविता तनूनाम् पृथनाजुतगुम् सहमानमुग्रमग्नि प्रपदस्ता आदो सनः परिदुर्गान् विश्वक्षामद्देव अदुरितात्यग्निः प्रत्नोजकमेड्यो अदर्शनास्तहोता नवसत्सीम् स्वाम् च अग्ने तन्वम् पिप्रय स्वास्मभ्यम् च सौभगमायजस्वाम् गोभिर्जिष्टमयजो निषिक्तम् तवे इन्द्र विष्णुर्सञ्चरेम नागस्य पुष्टमपि संवसानो वै